शुद्धसत्त्वस्वरूपायै नमः। ॐ शुद्धचरितायै नमः। ॐ कात्यायिन्यै नमः। ॐ हिंसाक्रोधवर्जितायै नमः। ॐ नित्यानन्ददायै नमः। ॐ सौन्दर्यरत्नकर्यै नमः। ॐ वारह्यै नमः। ॐ योगानन्ददायै नमः। ॐ वरनिधियै नमः। ॐ रिपुक्षयमयायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ निगमार्थगोचर्यै नमः। ॐ मोक्षद्वारायै नमः। ॐ मोक्षद्वारकपाटपाटनकर्यै नमः। ॐ ब्रह्माण्डपालिन्यै नमः। ॐ अण्डपिण्डब्रह्माण्डरक्षकायै नमः। ॐ लीलानाटकसूत्रखेदनायै नमः। ॐ विज्ञानदीपाङ्कुरायै नमः। ॐ अन्नब्रह्मायै नमः। ॐ अन्नदानायै नमः। ॐ नित्यान्नदानैश्वर्यै नमः। ॐ सदाशुभकर्यै नमः। ॐ त्रिजलैश्वर्यै नमः। ॐ त्रिलहर्यै नमः। ॐ अरिक्षान्तसमस्तवर्णकर्यै नमः। ॐ सोमांशुबिम्बाधर्यै नमः। ॐ क्षात्रतृणङ्कर्यै नमः। ॐ त्रिभुवनतारिण्यै नमः। ॐ कृपामयै नमः। ॐ पतितोद्धारिण्यै नमः। ॐ पतिहारिण्यै नमः। ॐ पतितपावन्यै नमः। ॐ पातकनिवारण्यै नमः। ॐ नरकनिवारण्यै नमः। ॐ इन्द्रमुकुटमणिराजितचरणायै नमः। ॐ रोगशोकतापपापहरे नमः। ॐ महाघोरायै नमः। ॐ श्मशानालयायै नमः। ॐ गृहसदनायै नमः। ॐ मुनिहृदयनिवासिन्यै नमः। ॐ आद्यै नमः। ॐ अनाद्यै नमः। ॐ सुराध्यै नमः। ॐ भवाब्ध्यै नमः। ॐ भवाद्यै नमः। ॐ भावाद्यै नमः। ॐ जगन्मोहिन्यै नमः। ॐ शत्रुसंहारिण्यै नमः। ॐ उच्चाटनायै नमः। ॐ प्रेत उच्चाटनाय नमः। ॐ बाध उच्चाटनाय नमः। ॐ वामप्रयोग उच्चाटनाय नमः। ॐ स्वर्गदात्र्यै नमः। ॐ कल्पवल्यै नमः। ॐ सुभक्ता अनुरत्यै नमः। ॐ जपध्यानपूजप्रियायै नमः। ॐ शरश्चन्द्रकोटिप्रभापुञ्जायै नमः। ॐ महामेघकाळ्यै नमः। ॐ महागुप्तभावायै नमः। ॐ विश्वघौघनिवारिण्यै नमः। ॐ विश्वाम्भर्यै नमः। ॐ क्षीराब्धिहृदये नमः। ॐ वारिराशिनिलयायै नमः। ॐ जगज्जात्र्यै नमः। ॐ स्थितिसंहारकारिण्यै नमः। ॐ कर्पूराघृत आरतिप्रियायै नमः। ॐ महामेधायै नमः। ॐ गुणत्रयविभाविन्यै नमः। ॐ महास्मृत्यै नमः। ॐ दारुण्यै नमः। ॐ कारुण्यै नमः। ॐ चापहस्ते नमः। ॐ घोरगदाधरे नमः। ॐ बाणाभुशुण्डिपरिगायुधधारे नमः। ॐ अतिसुन्दर्यै नमः। ॐ स्वरुधारायै नमः। ॐ प्रत्यङ्गिहवनप्रीतायै नमः। ॐ समयायै नमः। ॐ दशमहाविद्यायै नमः। ॐ भवजनहरायै नमः। ॐ स्वर्गापवर्गप्रदे नमः। ॐ शरणागतकारुण्यै नमः। ॐ वश्यै नमः। ॐ विघ्नौघसम्भेदिन्यै नमः। ॐ रिपुरुण्डभेदिन्यै नमः। ॐ योषाकर्षणकारिण्यै नमः। ॐ दुष्टनिग्रहायै नमः। ॐ धूम्रवर्णायै नमः। ॐ त्रय्ये नमः। ॐ त्रिशक्त्यै नमः। ॐ गुणागुणवर्धिन्यै नमः। ॐ कट्वाङ्गधारिण्यै नमः। ॐ खर्वकण्डिन्यै नमः। ॐ घूर्णताक्ष्यै नमः। ॐ छिन्नसमस्तस्वरूपिण्यै नमः। ॐ तारास्वरूपिण्यै नमः। ॐ नाट्यप्रियायै नमः। ॐ बलिपूज्यां प्रियायै नमः। ॐ यन्त्रनिवासिन्यै नमः। ॐ यन्त्रप्रकाशिन्यै नमः। ॐ श्रीचक्रवासिन्यै नमः। ॐ बकुलसुवासनगम्यायै नमः। ॐ बगलरूपिण्यै नमः। ॐ भव्यरूपे नमः। ॐ दिव्यमूर्ते नमः। ॐ श्यामलाङ्गिने नमः। ॐ तौळवदेशविराजितायै नमः। ॐ वाक्सिद्धिदायै नमः। ॐ विशुद्धचक्रनिलयायै नमः। ॐ कर्पूरप्रियायै नमः। ॐ कर्पूराङ्ग्यै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ गूढकुल्फायै नमः। ॐ कुण्डलिने नमः। ॐ भद्रमूर्त्यै नमः। ॐ श्री शारदातनयाराध्यायै नमः। ॐ शान्तिमत्यै नमः। ॐ निर्लेपायै नमः। ॐ आधारायै नमः। ॐ निराधारायै नमः। ॐ निष्कामायै नमः। ॐ निरीश्वरायै नमः। ॐ पापनाशिन्यै नमः। ॐ दुर्लभायै नमः। ॐ दुःखहन्त्यै नमः। ॐ दुराचारशमन्यै नमः। ॐ दोषवर्जितायै नमः। ॐ सान्द्रकरुणायै नमः। ॐ निःसंशयायै नमः। ॐ भवनाशिन्यै नमः। ॐ मृत्युमथिन्यै नमः। ॐ श्वासदायिन्यै नमः। ॐ महातन्त्रायै नमः। ॐ महामन्त्रायै नमः। ॐ महायन्त्रायै नमः। ॐ जागिरिण्यै नमः। ॐ रौद्ररूपायै नमः। ॐ हृदयायै नमः। ॐ राजराजार्चितायै नमः। ॐ करुणारससागरायै नमः। ॐ क्षेत्रेश्यै नमः। ॐ क्षेत्रस्वरूपायै नमः। ॐ क्षेत्रज्ञायै नमः। ॐ क्षेत्रज्ञपालिन्यै नमः। ॐ विजयायै नमः। ॐ शूर्पणखायै नमः। ॐ मांसनिष्ठायै नमः। ॐ हेमवर्णायै नमः। ॐ माङ्गल्यधारिण्यै नमः। ॐ वृषरूढायै नमः। ॐ शिवात्मिकायै नमः। ॐ मणिपुराब्जनिलयायै नमः। ॐ स्वादिष्टनाम्बुजगतायै नमः। ॐ गूढान्नप्रीतमानसायै नमः। ॐ फलहारप्रियायै नमः। ॐ कदलीफलप्रियायै नमः। ॐ अतिगर्वितायै नमः। ॐ सहनाशीलायै नमः। ॐ क्षमयाधरित्र्यै नमः। ॐ अचिन्त्यरूपायै नमः। ॐ युगन्धरायै नमः। ॐ बलिप्रियायै नमः। ॐ श्रीचक्रपीठनिवेशितनिजाश्रितायै नमः। ॐ गुरुप्रियायै नमः। ॐ गुरुमण्डलरूपिण्यै नमः। ॐ नामपारायणप्रीतायै नमः। ॐ पापारण्यदवनालायै नमः। ॐ जपापुष्पनिभाकृते नमः। ॐ जपाञ्जलिप्रीतायै नमः। ॐ काव्यकलायै नमः। ॐ परममन्त्रविभेदिन्यै नमः। ॐ भक्तमानसहंसिकायै नमः। ॐ बिन्दुतर्पणसन्तुष्टायै नमः। ॐ कामसञ्जीविन्यै नमः। ॐ सर्वसाक्षिण्यै नमः। ॐ सर्वगुणवर्जितायै नमः। ॐ हविर्भोक्त्यै नमः। ॐ श्रीशामनोविलासिन्यै नमः। ॐ श्रीशाप्रियायै नमः। ॐ श्रीशारदायै नमः। ॐ श्रीशवासविपूजितायै नमः। ॐ सद्गतिदायिन्यै नमः। ॐ दैत्यहन्त्र्यै नमः। ॐ लयकर्यै नमः। ॐ सदा पूर्णेश्वर्यै नमः। ॐ अष्टलक्ष्म्यै नमः। ॐ अष्टलक्ष्मीस्वरूपिण्यै नमः। ॐ वसुदैवकुटुम्बायै नमः। ॐ सुषुम्नाख्यायै नमः। ॐ वाग्देव्यै नमः। ॐ ध्यानप्रियायै नमः। ॐ मानसपूजसन्तुष्टायै नमः। ॐ पञ्चामृताभिषेकप्रीतायै नमः। ॐ लोकाम्बिकायै नमः। ॐ भ्रमराम्बिकायै नमः। ॐ दिव्यात्मिकायै नमः। ॐ महिमान्वितायै नमः। ॐ महामहिमान्वितायै नमः। ॐ भवताराण्यै नमः। ॐ श्रीदुर्गाशक्त्यै नमः। ॐ वरगुणपूर्णायै नमः। ॐ रुद्राम्बिकायै नमः। ॐ भक्तभीतिभञ्जनायै नमः। ॐ वीणाधारिण्यै नमः। ॐ पुस्तकग्रन्थहस्ते नमः। ॐ कलशकण्टकै नमः। ॐ आरूढरूपिण्यै नमः। ॐ ब्रह्मकाळ्यै नमः। ॐ विष्णुकाळ्यै नमः। ॐ भैरविभूतङ्काळ्यै नमः। ॐ स्त्रीलोकङ्काळ्यै नमः। ॐ मृगहसने नमः। ॐ वीरशक्त्यै नमः। ॐ काटेर्यै नमः। ॐ रक्तकाटेर्यै नमः। ॐ नीलकाटेर्यै नमः। ॐ उग्रकाटेर्यै नमः। ॐ आदिकाटेर्यै नमः। ॐ सर्वग्रहोच्चाटनायै नमः। ॐ विनोदशक्त्यै नमः। ॐ निग्रहशक्त्यै नमः। ॐ सकलकार्यविनोदिन्यै नमः। ॐ घोरावतारायै नमः। ॐ शास्त्रवेदप्रदायै नमः। ॐ सर्वशास्त्रबलिप्रियायै नमः। ॐ रक्तपान्यै नमः। ॐ शास्त्रपानयै नमः। ॐ सत्यात्मयै नमः। ॐ सर्वशास्त्रधारमूर्तयै नमः। ॐ कालिकपालियै नमः। ॐ वैष्णोदेव्यै नमः। ॐ शत्रुरक्तमांसभक्षिण्यै नमः। ॐ सकलविषच्छेदिन्यै नमः। ॐ धनुशास्त्रविनोदिन्यै नमः। ॐ भृङ्गेश्वर्यै नमः। ॐ नरमृगवज्रपञ्चकधारिण्यै नमः। ॐ त्रिपुरभयङ्करिण्यै नमः। ॐ सर्वशूलनिवारिण्यै नमः। ॐ कुटिलदानवशिक्षकारण्यै नमः। ॐ रुद्रावतारेश्वर्यै नमः। ॐ रथरुद्रात्मयै नमः। ॐ पञ्चभूतेश्वर्यै नमः। ॐ कालभद्र्यै नमः। ॐ सुमुखायै नमः। ॐ सर्वभूतबाधादूरिण्यै नमः। ॐ शूलिनिहवनप्रीतायै नमः। ॐ क्षेत्रपालिन्यै नमः। ॐ कालोत्तरोत्तरायै नमः। ॐ विश्वविजृम्भणीयै नमः। ॐ स्वर्णालङ्कृतभूषितायै नमः। ॐ जगद्वन्द्यै नमः। ॐ प्रकरकलनाकल्पवल्यै नमः। ॐ अनन्तशक्त्यै नमः। ॐ मायाधरायै नमः। ॐ चोराग्न्यै नमः। ॐ चोरभीतिहारिण्यै नमः। ॐ तस्करभयविमुक्तायै नमः। ॐ तस्करशिक्षायै नमः। ॐ सर्वभूतापहारिण्यै नमः। ॐ मोक्षमङ्गलदायिन्यै नमः। ॐ मङ्गलवारप्रियायै नमः। ॐ शुक्रवासरपूजनायै नमः। ॐ श्रीं ह्रीं क्लीं ऐं बीजायै नमः। ॐ ऐङ्कर्यै नमः। ॐ श्रीङ्कर्यै नमः। ॐ श्रीशायै नमः। ॐ विद्वत्त्रितायै नमः। ॐ विद्वत्त्रदायै नमः। ॐ व्यक्तमूर्तायै नमः। ॐ अमूर्तिकायै नमः। ॐ त्रयमूर्तिस्वरूपिण्यै नमः। ॐ सर्वतीर्थात्मिकायै नमः। ॐ सर्वमन्त्रात्मिकायै नमः। ॐ सर्वयन्त्रात्मिकायै नमः। ॐ सर्वतत्त्वात्मिकायै नमः। ॐ सर्वमुद्रात्मिकायै नमः। ॐ सर्वपीठात्मिकायै नमः। ॐ सर्वशक्त्यात्मिकायै नमः। ॐ सर्वचक्रात्मिकायै नमः। ॐ सर्ववर्णात्मिकायै नमः। ॐ सर्वविद्यात्मिकायै नमः। ॐ सर्वयोगात्मिकायै नमः। ॐ सर्वनादात्मिकायै नमः। ॐ सर्वशब्दात्मिकायै नमः। ॐ सर्वविश्वात्मिकायै नमः। ॐ सर्वदीक्षात्मिकायै नमः। ॐ सर्वसर्वात्मिकायै नमः। ॐ जगन्मातृकायै नमः। ॐ अनघायै नमः। ॐ आह्लादजनन्यै नमः। ॐ श्रीचक्रपीठसुरपूजितायै नमः। ॐ दीपधूपारतिप्रियायै नमः। ॐ तोयप्रोक्षणसन्तुष्टायै नमः। ॐ श्रीचक्रपीठविराजितायै नमः। ॐ पञ्चहवनसन्तुष्टायै नमः। ॐ भस्मप्रसादिन्यै नमः। ॐ चित्तभ्रमणदूरे नमः। ॐ व्याधिनिर्मुक्ते नमः। ॐ श्रीभगवती धूमावती शक्तिदुर्गा महाकाल्यै नमः। नमः नमः। ॐ श्रीज्योतिर्मयी शक्तिदुर्गायै नमो नमः। इति श्री श्रीशावासविकृत ॐ श्रीशक्तिपीठं श्रीज्योतिर्मयी शक्तिदुर्गा महाकाली सहस्रनामावली सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। शान्तिः शान्तिः शान्तिः।